यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अधर्मस्य तदात्मानम् सृजाम्यहम् परित्राणाय साधूना विना दुष्कृता धर्म संस्था थाय संुगे युगे, युगे। देवं कंसचाणुरमर्दनम देवकी कि कृष्णो वन्दे जगद्गुरु कृष्णौ वन्दे जगद्गुरुम् ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ Bhagavanu श्रीभगवानुवाच ऊर्ध्वमूलमदः शाखम् अश्वत्थं छन्दांसि यस्य पर्णानि यस्तं वेदस वेदवित् अधश्च ऊर्ध्वं प्रसृतास्तस्य शाख गुणप्रवृद्ध विषयप्रवालाः कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न ना चादिर्न ना च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यै यस्मिन् गता न निवर्तन्ति भूयः तमेव प्रपद्ये यतः प्रवृत्तिः प्रसुता पुराणि निर्माणमोहा जितसङ्गदोषा अध्यात्मनिद्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसञ्जैर् गच्छन्त मूढा पदमव्ययन्तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांसो जीवलोके जीवभूतः सनातनः मनःषष्ठानिन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरञ्जयदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वा स्यात् श्रोत्रं चक्षुस्पर्शनञ्च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपशेवते उत्क्रामन्तं स्थितौ वापि पुञ्जानौ वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम् यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसः यदादित्यगतं तेजो जगद्भाषयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि पुष्णामि चौदश चौषधि सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणपानसमायुक्तं पचाम्यन्न चतुर्विधं सर्वस्य चाहं हृदिशून् हृदिशून्निविष्टो मत्त मत्तस्मृतिर्ज्ञानमपोहनञ्च वेदश्च रहमेव वेद्यो वेदान्तकृद्वेदविदेहचाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कुटस्थोक्षर उच्यते उत्तम पुरुषस्तन्य परमात्मेदार यो लोकत्रय आवेश्य बिहर्त व्यय ईश्वर यस्माक्षरमती तो हम अक्षरादि चोत्तम लोके वेदे च प्रथित यो मामेवमसम्मूढो जानाति पुरुषोत्तमम् स भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध् एतद्बुद्ध्वा बुद्धिमान् बुद्ध, स्यात् कृतकृत्यश्च भारत तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु योगे सं वासुदेवं व्रज प्रियं धर्म संस्थापकं वीरं कृष्णुरु श्रीगुरुचरण सरोज रज सुधारी, बरन विमल जसु जोदाय चारि बुद्धिहीन तनु जानिके सुमिरौ पवन कुमार बलबुद्धि विद्या मोहि हर कलेस विकार। जय हनुमान ज्यान गुन सागर जय कपि सती उजागर रामदूत अतुलित बलधामा अंजनि पुत्र पवन नामा महावीर विक्रम बजरंगी कुमति निवार सुमति के संगी कंचन बरन सुबेसा कानन कुण्डल कुञ्चित केसा हाथ विराजे कान्धे मूज जने उसाजे शङ्कर सुवन केसरी नन्दन तेज प्रताप महा जगवन्दन विद्यावान पुनीयति चातुर राम काज करिवे को आतुर प्रभु चरित्र सुनि कोरसिया राम लखन सीतामन बसिया सूक्ष्मरूप धरि सियहि दिखावा विकट रूप धरि लङ्क जरावा रूप धरि असुर संहारे रामचंद्र कहीं भी कंठ लगावे सनकादिक ब्रह्मादि मुनि सा नारद सारद सहित अहिसा जम कुबेर दिख पाल ते कभी को सके कहाँ ते तुम उपकार की बही राम मिलाय राज पद दीना तुमरो मंत्र विभीषण माना लंकेश्वर है सब जग जाना जुग सहस्र जो जन पर भानु ली लोता ही मधुर फल जानू प्रभु जल लांगी गए अचरज नही दुर्गम काज जगत के जेते सुगम अनुग्रह तुम्हारे देते राम दुआरे तुम रखवारे बोतन आज्ञा बिनु पैसारे सब सुख लह तुम्हारी सरना तुम रक्षक काहू को डरना आपन तेज संभारो आप लोक हाकते कापे भूत पिशाच निकट नहीं आवे महावीर जब नाम सुनावे नासे रोग हरे सब पीरा जपत निरन्तर हनुमत वीरा संकट ते हनुमान छुडावे मन क्रम वचन ते सब पर राम तपस्वी राजा दिन के काज सकल तुम साजा और मनोरथ जो कोई लावे सोई अमित जीवन फल पावे चारों जुग पर ताप तुम्हारा है पर सिद्ध जगत उजियारा साधु संत के तुम रखवारे असुर निकंदन राम दुलारे अष्ट सिद्धि नौ निधि के दाता असवर दीन जानकी माता राम रसायन तुम्हारे पासा सदा रहो रघुपति के दासा तुम्हारे भजन राम को पावे जनम जनम के दुख बिसरावे अंत काल रघुबर पुर जाई जहाँ जन्म हरि भक्त कहाई और देवता चितन धरई हनुमत से सर्व सुख करई 구독아 <laughs>